भीमरूपी महारुद्र वज्र हनुमान मारुति बनारी अंजनी सूत रामदूत प्रभंजन महाबली प्राणदाता सकला उठबी बळे सौख्यकारी दुःखहारी दूत वैष्णव गायक। जय श्री राम, जय वीर हनुमान, जय बजरंगबली। बंधुगण, आज नूतन वर्ष आपणଙ୍କୁ ଓ ଆପଣଙ୍କ ପରିବାରକୁ ଲିସା ମହାନ୍ତି ମୋଟିଭେସନାଲ ଲାଇଫ୍ ଚ୍ୟାନେଲ ତରଫରୁ ଅନେକ ଅନେକ ଶୁଭେଚ୍ଛା ଓ ଶୁଭକାମନା। ଏହି ନୂତନ ବର୍ଷରେ ପ୍ରଭୁ ହନୁମାନଜୀ ମହାରାଜ ଆପଣଙ୍କୁ ସମସ୍ତ ଦୁଃଖ ସଙ୍କଟ ରୋଗ ବ୍ୟାଧି ଋଣରୁ ମୁକ୍ତ କରନ୍ତୁ। ବନ୍ଧୁଗଣ, ଆଜି ମୁଁ ହନୁମାନଜୀ ମହାରାଜଙ୍କର ଏକ ମହାଶକ୍ତିଶାଳୀ ଏବଂ ପ୍ରଭାବଶାଳୀ ମନ୍ତ୍ର ବିଷୟରେ କହିବି, ଯାହାର ଶ୍ରବଣ ମାତ୍ରେ ଜୀବନରେ ଥିବା ବାଧା ଦୁଃଖ ସଙ୍କଟ ଦୂରେଇ ଯିବ, ଦୁଃସାଧ୍ୟ ମନସ୍କାମନା ପୂରଣ ହେବା ସହ ସବୁ କାର୍ଯ୍ୟରେ ଆପଣଙ୍କୁ ସଫଳତା ପ୍ରାପ୍ତି ହେବ। ତେଣୁ ଆସନ୍ତୁ ଆଜି ନୂଆ ବର୍ଷର ଆରମ୍ଭରେ ହନୁମାନଜୀ ମହାରାଜଙ୍କର ଏହି ଦିବ୍ୟ ଶକ୍ତିଶାଳୀ ମନ୍ତ୍ର 108 ଥର ଶ୍ରବଣ କରିବା। ତାହା ପୂର୍ବରୁ ସନାତନ ଧର୍ମ ସହିତ ଯୋଡ଼ି ହୋଇ ରହିବା ପାଇଁ ଲିସା ମହାନ୍ତି ମୋଟିଭେସନାଲ ଲାଇଫ୍ ଚ୍ୟାନେଲକୁ ସବସ୍କ୍ରାଇବ୍ କରି ଭିଡ଼ିଓକୁ ଗୋଟିଏ ଲାଇକ୍ କରିଦିଅନ୍ତୁ ଏବଂ କମେଣ୍ଟରେ ଜୟ ଶ୍ରୀରାମ, ଜୟ ହନୁମାନ ନିଶ୍ଚୟ ଲେଖନ୍ତୁ। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तुते। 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 ॐ श्री। वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते। ॐ श्री वज्रदेहाय वायुपुत्राय अञ्जनीसुताय जनाश्रयाय रामभक्ताय नमोऽस्तु ते।